अथ 10मः सर्गः। विदर्शिता यदा देवी कुब्जया पापया भृशम् तदा शेते स्म सा भूमौ दिग्धविद्धेव किन्नरी। निश्चित्य मनसा कृत्यम् सा सम्यगिति भामिनी मन्थरायैषणैः सर्वमाचचक्षे विचक्षणा। सा दीना निश्चयम् कृत्वा मन्थरा वाक्यमोहिता नागकन्येव निःश्वस्य दीर्घमुष्णम् च भामिनी। मुहूर्तम् चिन्तयामास मार्गमात्मसुखावहम् सा सुहृच्चार्थकामा च तन्निशम्य विनिश्चयम् बभूव परमप्रीता सिद्धिम् प्राप्येव मन्थरा। अथ सा ऋषिता देवी सम्यक् कृत्वा विनिश्चयम् संविवेशा बला भूमौ निवेश्य भ्रुकुटिम् मुखे। ततश्चित्राणि माल्यानि दिव्यान्याभरणानि च अपविद्धानि कैकेय्या तानि भूमिम् प्रपेदिरे। तया तान्यपविद्धानि माल्यान्याभरणानि च अशोभयन्त वसुधाम् नक्षत्राणि यथा नभः। क्रोधागारे च पतिता सा बभौ मलिनाम्बरा एकवेणीम् दृढाम् बद्ध्वा गतसत्त्वेव किन्नरी। आज्ञाप्यतु महाराजो राघवस्याभिषेचनम् उपस्थानमनुज्ञाप्य प्रविवेश निवेशनम्। अद्य रामाभिषेको वै प्रसिद्ध इति जज्ञिवान् प्रियारुहो प्रियमाख्यातुम् विवेशान्तः पुरम् वशी। स कैकेय्या गृहम् श्रेष्ठम् प्रविवेश महायशाः पाण्डुराभ्रमिवाकाशम् राहुयुक्तम् निशाकरः शुकबैः समायुक्तम् क्रौञ्च हंसरुतायुतम् वादित्ररवसङ्घुष्टम् कुब्जा वामनिकायुतम् लतागृहैश्चित्रगृहैश्चम्पकाशोकशोभितैः दान्तराजतसौवर्णवेदिकाभिः समायुतम् नित्यपुष्पफलैर्वृक्षैर्वापीभिरुपशोभितम् दान्तराजतसौवर्णैः संवृतम् परमासनैः विविधैरन्नपानैश्च भक्ष्यैश्च विविधैरपि उपपन्नम् महार्हैश्च भूषणैस्त्रिदिवोपमम्। स प्रविश्य महाराजः स्वमन्तः पुरमृद्धिमत् न ददर्श स्त्रियम् राजा कैकेयीम् शयनोत्तमे। स कामबलसंयुक्तो रत्यर्थी मनुजाधिपः अपश्यन्दयिताम् भार्याम् पप्रच्छ विषसाद च न हि तस्य पुरा देवी ताम् वेलामत्यवर्तत। न च राजा गृहम् शून्यम् प्रविवेश कदाचन ततो गृहगतो राजा कैकेयीम् पर्यपृच्छत यथा पुरमविज्ञाय स्वार्थलिप्सुमपण्डिताम्। प्रतिहारी त्वथोवाच सन्त्रस्ता तु कृताञ्जलिः देवदेवी भृशम् क्रुद्धा क्रोधागारमभिद्रुता। प्रतिहार्यावचः श्रुत्वा राजा परमदुर्मनाः विषसाद पुनर्भूयो लुलितव्याकुलेन्द्रियः। तत्र ताम् पतिताम् भूमौ शयानाम तथोचिताम् प्रतप्त इव दुःखेन सोपश्यज्जगतीपतिः। सवृद्धस्तरुणीम् भार्याम् प्राणेभ्योऽपि गरीयसीम् अपापः पापसङ्कल्पाम् ददर्श धरणीतले। लतामिव विनिष्कृताम् पतिताम् देवतामिव किन्नरीमिव निर्धूताम् च्युतामप्सरसम् यथा मायामिव परिभ्रष्टाम् हरिणीमिव संयताम् करेणुमिव दिग्धेन विद्धाम् मृगयुनावने महागज इवारण्ये स्नेहात् परमदुःखिताम् परिमृज्य च पाणिभ्यामभिसन्त्रस्तचेतनः। कामी कमलपत्राक्षीमुवाच वनितामिदम् न तेऽहमभिजानामि क्रोधमात्मनि संश्रितम् देवि केनाभियुक्तासि केन वासि विमानिता। यदिदम् मम दुःखाय शेषे कल्याणि पांसुषु भूमौ शेषे किमर्थम् त्वम् मयि कल्याणचेतसि भूतोपहत चित्तेव मम चित्तप्रमाथिनी। सन्ति मे कुशला वैद्यास्त्वभितुष्टाश्च सर्वशः सुखिताम् त्वाम् करिष्यन्ति व्याधिमाचक्ष्वभामिनी। कस्य वापि प्रियम् कार्यम् केन वा विप्रियम् कृतम् कः प्रियम् लभतामद्य को वा सुमहदप्रियम्
मारौत्सीर्मा च कार्षीस्त्वम् देवि सम्परिशोषणम् अवध्यो वध्यताम् को वा वध्यः को वा विमुच्यताम् दरिद्रः को भवेदाढ्यो द्रव्यवान् वाप्य किञ्चनः अहम् च हि मदीयाश्च सर्वे तव वशानुगाः न ते कञ्चिदभिप्रायम् व्याहन्तुमहमुत्सहे आत्मनो जीवितेनापि ब्रूहि यन्मनसि स्थितम् बलमात्मनि जानन्ति न माम् शङ्कितुमर्हसि करिष्यामि तव प्रीतिम् सुकृतेनापि ते शपे यावदावर्तते चक्रम् तावतीमेव वसुन्धरा द्राविडाः सिन्धुसौवीराः सौराष्ट्रा दक्षिणापथाः वङ्गाङ्गमगधा मत्स्याः समृद्धाः काशिकोसलाः तत्र जातम् बहुद्रव्यम् धनधान्यमजाविकम् ततो वृणीष्व कैकेयि यद्यत्वम् मनसेच्छसि किमायासेन ते भीरु उत्तिष्ठोत्तिष्ठ शोभने तत्त्वम् मे ब्रूहि कैकेयि यतस्ते भयमागतम् तत्ते व्यपनयिष्यामि नीहारमिव रश्मिवान् तथोक्ता सा समाश्वस्ता वक्तुकामा तदप्रियम् परिपीडयितुम् भूयो भर्तारमुपचक्रमे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 10मः सर्गः।